ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। श्रीमन्नारायणीयं दशकं 20 श्लोका 2। अभिष्टुतः तत्र अभिष्टुतः तत्र मुनीश्वरैः त्वं मुनीश्वरैः त्वम् अभिष्टुतस्तत्र मुनीश्वरैस्त्वम् अभिष्टुतस्तत्र मुनीश्वरैस्त्वम् राज्ञः स्वतुल्यं राज्ञः स्वतुल्यं सुतम् अर्थ्यमानः सुतम् अर्थ्यमानः राज्ञः स्वतुल्यं सुतमर्थ्यमानः राज्ञः स्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्ये अहम् इति ब्रुवाणः अहम् इति ब्रुवाणः स्वयं जनिष्ये अहमिति ब्रुवाणः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते स्थिरोदधा बर्हिषि विश्वमूर्ते स्वयं जनिष्येऽहमिति ब्रुवाणः स्थिरोदधा बर्हिषि विश्वमूर्ते स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः स्थिरोदधा बर्हिषि विश्वमूर्ते अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्वतुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः स्थिरोदधा बर्हिषि विश्वमूर्ते अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञस्तुल्यं सुतमर्थ्यमानः स्वयं जनिष्येऽहमिति ब्रुवाणः तिरोदधा बर्हिषि विश्वमूर्ते।